वेदान्तवेद्यं वरयोगिरूपं जगत्प्रकाशं सुरलोकपूज्यम् इष्टार्थसिद्धिं करुणाकरेशं श्रीपादराजं शरणं प्रपद्ये। योगीशरूपं परमात्मवेषं सदानुरागं सहकार्यरूपं वरप्रसादं विबुधैकसेव्यं श्रीपादराजं शरणं प्रपद्ये। काषायवस्त्रं करदण्डधारिणं कमण्डलुं पद्मकरेण शङ्खं चक्रं गदाभूषितभूषणाढ्यं श्रीपादराजं शरणं प्रपद्ये। भूलोकसारं भुवनैकनाथं नादादिनाथं नरलोकनाथं कृष्णावतारं करुणाकटाक्षं श्रीपादराजं शरणं प्रपद्ये। लोकाभिरामं गुणभूषणाढ्यं तेजो मुनिश्रेष्ठमुनिवरेण्यं समस्तदुःखानि विनाशयन्तं श्रीपादराजं शरणं प्रपद्ये। कृष्णासुतीरे वसते प्रसिद्धं श्रीपादश्रीवल्लभयोगिमूर्तिं सर्वे जनैश्चिन्तितकल्पवृक्षं श्रीपादराजं शरणं प्रपद्ये। मन्त्राभिराजं यतिराजपूज्यं त्रैलोक्यनाथं जनसेव्यनाथम् आनन्दचित्तं अखिलात्मतेजं श्रीपादराजं शरणं प्रपद्ये। मन्त्रानुगम्यं महानिर्मितेजं महाप्रकाशं महाशान्तमूर्तिं त्रैलोक्यचित्तं अखिलात्मतेजं श्रीपादराजं शरणं प्रपद्ये। श्रीपादाष्टकम् इदं पुण्यं प्रातुरुद्धाय यः पठेत् कोटिजन्मकृतं पापं स्मरणेन विनश्यति। वेदान्तवेद्यं वरयोगिरूपं जगत्प्रकाशं सुरलोकपूज्यम् इष्टार्थसिद्धिं करुणाकरेशं श्रीपादराजं शरणं प्रपद्ये। योगीशरूपं परमात्मवेषं सदानुरागं सहकार्यरूपं वरप्रसादं विबुधैकसेव्यं श्रीपादराजं शरणं प्रपद्ये। काषायवस्त्रं करदण्डधारिणं कमण्डलुं पद्मकरेण शङ्खं चक्रं गदाभूषितभूषणाढ्यं श्रीपादराजं शरणं प्रपद्ये। भूलोकसारं भुवनैकनाथं नादादिनाथं नरलोकनाथं कृष्णावतारं करुणाकटाक्षं श्रीपादराजं शरणं प्रपद्ये। लोकाभिरामं गुणभूषणाढ्यं। तेजो मुनिश्रेष्ठमुनिवरेण्यं समस्तदुःखानि विनाशयन्तं श्रीपादराजं शरणं प्रपद्ये। कृष्णासु तीरे वसते प्रसिद्धं श्रीपादश्रीवल्लभयोगिमूर्तिं सर्वे जनैश्चिन्तितकल्पवृक्षं श्रीपादराजं शरणं प्रपद्ये। मन्त्राभिराजं यतिराजपूज्यं त्रैलोक्यनाथं जनसेव्यनाथं आनन्दचित्तं अखिलात्मतेजं श्रीपादराजं शरणं प्रपद्ये। मन्त्रानुगम्यं महानिर्मितेजं महाप्रकाशं महाशान्तमूर्तिं त्रैलोक्यचित्तं अखिलात्मतेजं श्रीपादराजं शरणं प्रपद्ये। श्रीपादाष्टकम् इदं पुण्यं प्रातुरुद्धाय यः पठेत् कोटिजन्मकृतं पापं स्मरणेन विनश्यति। वेदान्तवेद्यं वरयोगिरूपं जगत्प्रकाशं सुरलोकपूज्यं इष्टार्थसिद्धिं करुणाकरेशं श्रीपादराजं शरणं प्रपद्ये। योगीशरूपं परमात्मवेषं सदानुरागं सहकार्यरूपं वरप्रसादं विबुधैकसेव्यं श्रीपादराजं शरणं प्रपद्ये। काषायवस्त्रं करदण्डधारिणं कमण्डलुं पद्मकरेण शङ्खं चक्रं गदाभूषितभूषणाढ्यं श्रीपादराजं शरणं प्रपद्ये। भूलोकसारं भुवनैकनाथं नादादिनाथं नरलोकनाथं कृष्णावतारं करुणाकटाक्षं श्रीपादराजं शरणं प्रपद्ये। लोकाभिरामं गुणभूषणाढ्यं तेजो मुनिश्रेष्ठमुनिवरेण्यं समस्तदुःखानि विनाशयन्तं श्रीपादराजं शरणं प्रपद्ये। कृष्णासु तीरे वसते प्रसिद्धं श्रीपादश्रीवल्लभयोगिमूर्तिं सर्वे जनैश्चिन्तितकल्पवृक्षं श्रीपादराजं शरणं प्रपद्ये। मन्त्राभिराजं यतिराजपूज्यं त्रैलोक्यनाथं जनसेव्यनाथं आनन्दचित्तं अखिलात्मतेजं श्रीपादराजं शरणं प्रपद्ये। मन्त्रानुगम्यं महानिर्मितेजं महाप्रकाशं महाशान्तमूर्तिं त्रैलोक्यचित्तं अखिलात्मतेजं श्रीपादराजं शरणं प्रपद्ये। श्रीपादाष्टकम् इदं पुण्यं प्रातुरुद्धाय यः पठेत् कोटिजन्मकृतं पापं स्मरणेन विनश्यति। वेदान्तवेद्यं वरयोगिरूपं जगत्प्रकाशं सुरलोकपूज्यम् इष्टार्थसिद्धिं करुणाकरेशं श्रीपादराजं शरणं प्रपद्ये। योगीशरूपं परमात्मवेषं सदानुरागं सहकार्यरूपं वरप्रसादं विबुधैकसेव्यं श्रीपादराजं शरणं प्रपद्ये। काषायवस्त्रं करदण्डधारिणं कमण्डलुं पद्मकरेण शङ्खं चक्रं गदाभूषितभूषणाढ्यं श्रीपादराजं शरणं प्रपद्ये। भूलोकसारं भुवनैकनाथं नादादिनाथं नरलोकनाथं कृष्णावतारं करुणाकटाक्षं श्रीपादराजं शरणं प्रपद्ये। लोकाभिरामं गुणभूषणाढ्यं तेजो मुनिश्रेष्ठमुनिवरेण्यं समस्तदुःखानि विनाशयन्तं श्रीपादराजं शरणं प्रपद्ये। कृष्णासुतीरे वसते प्रसिद्धं श्रीपादश्रीवल्लभयोगिमूर्तिं सर्वे जनैश्चिन्तितकल्पवृक्षं श्रीपादराजं शरणं प्रपद्ये। मन्त्राभिराजं यतिराजपूज्यं त्रैलोक्यनाथं जनसेव्यनाथम् आनन्दचित्तं अखिलात्मतेजं श्रीपादराजं शरणं प्रपद्ये। मन्त्रानुगम्यं महानिर्मितेजं महाप्रकाशं महाशान्तमूर्तिं त्रैलोक्यचित्तं अखिलात्मतेजं श्रीपादराजं शरणं प्रपद्ये। श्रीपादाष्टकम् इदं पुण्यं प्रातुरुद्धाय यः पठेत् कोटिजन्मकृतं पापं स्मरणेन विनश्यति। वेदान्तवेद्यं वरयोगिरूपं जगत्प्रकाशं सुरलोकपूज्यम् इष्टार्थसिद्धिं करुणाकरेशं श्रीपादराजं शरणं प्रपद्ये। योगीशरूपं परमात्मवेषं सदानुरागं सहकार्यरूपं वरप्रसादं विबुधैकसेव्यं श्रीपादराजं शरणं प्रपद्ये। काषायवस्त्रं करदण्डधारिणं कमण्डलुं पद्मकरेण शङ्खं चक्रं गदाभूषितभूषणाढ्यं श्रीपादराजं शरणं प्रपद्ये। भूलोकसारं भुवनैकनाथं नादादिनाथं नरलोकनाथं कृष्णावतारं करुणाकटाक्षं श्रीपादराजं शरणं प्रपद्ये। लोकाभिरामं गुणभूषणाढ्यं तेजो मुनिश्रेष्ठमुनिवरेण्यं समस्तदुःखानि विनाशयन्तं श्रीपादराजं शरणं प्रपद्ये। कृष्णासु तीरे वसते प्रसिद्धं श्रीपादश्रीवल्लभयोगिमूर्तिं सर्वे जनैश्चिन्तितकल्पवृक्षं श्रीपादराजं शरणं प्रपद्ये। मन्त्राभिराजं यतिराजपूज्यं त्रैलोक्यनाथं जनसेव्यनाथं आनन्दचित्तं अखिलात्मतेजं श्रीपादराजं शरणं प्रपद्ये। मन्त्रानुगम्यं महानिर्मितेजं महाप्रकाशं महाशान्तमूर्तिं त्रैलोक्यचित्तं अखिलात्मतेजं श्रीपादराजं शरणं प्रपद्ये। श्रीपादाष्टकम् इदं पुण्यं प्रातुरुद्धाय यः पठेत् कोटिजन्मकृतं पापं स्मरणेन विनश्यति। वेदान्तवेद्यं वरयोगिरूपं जगत्प्रकाशं सुरलोकपूज्यं इष्टार्थसिद्धिं करुणाकरेशं श्रीपादराजं शरणं प्रपद्ये। योगीशरूपं परमात्मवेषं सदानुरागं सहकार्यरूपं वरप्रसादं विबुधैकसेव्यं श्रीपादराजं शरणं प्रपद्ये। काषायवस्त्रं करदण्डधारिणं कमण्डलुं पद्मकरेण शङ्खं चक्रं गदाभूषितभूषणाढ्यं श्रीपादराजं शरणं प्रपद्ये। भूलोकसारं भुवनैकनाथं नादादिनाथं नरलोकनाथं कृष्णावतारं करुणाकटाक्षं श्रीपादराजं शरणं प्रपद्ये। लोकाभिरामं गुणभूषणाढ्यं तेजो मुनिश्रेष्ठमुनिवरेण्यं समस्तदुःखानि विनाशयन्तं श्रीपादराजं शरणं प्रपद्ये। कृष्णासु तीरे वसते प्रसिद्धं श्रीपादश्रीवल्लभयोगिमूर्तिं सर्वे जनैश्चिन्तितकल्पवृक्षं श्रीपादराजं शरणं प्रपद्ये। मन्त्राभिराजं यतिराजपूज्यं त्रैलोक्यनाथं जनसेव्यनाथं आनन्दचित्तं अखिलात्मतेजं श्रीपादराजं शरणं प्रपद्ये। मन्त्रानुगम्यं महानिर्मितेजं महाप्रकाशं महाशान्तमूर्तिं त्रैलोक्यचित्तं अखिलात्मतेजं श्रीपादराजं शरणं प्रपद्ये। श्रीपादाष्टकम् इदं पुण्यं प्रातुरुद्धाय यः पठेत् कोटिजन्मकृतं पापं स्मरणेन विनश्यति। इति श्री वासुदेवानंद सरस्वती विरचितं श्रीपादवल्लभ अष्टकस्तोत्रं संपूर्णम्।